आचार्य पूज्यपाद स्वामी द्वारा रचित ष्टोपदेश ग्रंथ मंगलाचरण। प्रथमः श्लोकः। यस्य स्वयं स्वभावाप्तिरभावे कृत्सु न कर्मणः तस्मै संज्ञानरूपाय नमोस्तु परमात्मने। द्वितीय श्लोकः। योग्योपादानयोगेन दृशदः स्वर्णतामता द्रव्यादिस्वादिसम्पत्तावात्मनोऽप्यात्मता मता। तृतीय श्लोकः। वरं वृत्तिः पदं दैवं नावृत्तैर्वत नारकं छाया तपस्थयोर्भेदः प्रतिपालयतोर्महान्। चतुर्थ श्लोकः। यत्र भावः शिवं दत्ते द्योऽकि यद्दूरवर्तिनि यो न यत्याशु गव्यूतिं क्रोशार्धे किं ससीदति। पंचम श्लोकः। ऋषिकजमनातङ्कं दीर्घकालोपलालितं नाकेन कौकसां सौख्यं नाकेन कौकसामिव। षष्ठम श्लोकः। वासना मात्रमेवैतत् सुखं दुःखं च देहिनां तथा युद्धे जयन्त्येते भोगारोगा इवापदि। सप्तम श्लोकः। मोहेन संवृतं ज्ञानं स्वभावं लभते नै मत्तः पुमान् पदार्थानां यथा मदनको द्रवैः। अष्टम श्लोकः। वपुर्गृहं धनं दाराः पुत्रामित्राणि शत्रवः सर्वथान्यस्वभावानि मूढः स्वानि प्रपद्यते। नवम श्लोकः। दिग्देशेभ्यः खगायेत्य संवसन्ति नगे नगे स्वस्वकार्यवशाद्यान्ति देशे दिक्षु प्रगे प्रगे। दशम श्लोकः। विराधकः कथं हन्त्रे जनाय परिकुप्यति त्रयङ्गुलं पातयन् पद्भ्यां स्वयं दण्डेन पात्यते। एकादश श्लोकः। रागद्वेषद्वयी दीर्घ नेत्राकर्षणकर्मणा अज्ञानात् सुचिरं जीवः संसाराब्धौ भ्रमत्यसौ। द्वादश श्लोकः। विपद्भौ पदावर्ते पदिके वाति वाह्यते यावत्तावद्भवन्तन्याः प्रचुराः विपदः पुरः। त्रयोदशः श्लोकः। दुर्जयेन सुरक्षेण नश्वरेण धनादिना स्वस्थं मन्यो जनः कोऽपि ज्वरवानिव सर्पिषा। चतुर्दश श्लोकः। विपत्तिमात्मनो मूढः परेषामिव नेक्ष्यते दह्यमान् मृगाकीर्ण वनान्तरतरुस्थवत्। पंचदश श्लोकः। आयुर्वृद्धिक्षयोत्कर्ष हेतुं कालस्य निर्गमं वाञ्छतां धनिनामिष्टं जीवितात् सुतरां धनम्। षोडश श्लोकः। त्यागाय श्रेयसे वित्तं वित्तः सञ्चिनोति यः स्वशरीरं सपङ्केन स्नास्यामीति विलिम्पति। सप्तदश श्लोकः। आरम्भे तापकान् प्राप्ता वो तृप्ति प्रतिपादकान् अन्ते सुदुस्त्यजान् कामान् कामं कः सेवते शुधिः। अष्टादश श्लोकः। भवन्ति प्राप्य यत्सङ्गमशुचीनि शुचिन्यपि सकायः सन्त्यतापायस्तदर्थं प्रार्थना वृथा। एकोनविंशतिः श्लोकः। यज्जीवस्योपकाराय तद्देहस्यापकारकं यद्देहस्योपकाराय तज्जीवस्यापकारकम्। विंशतिः श्लोकः। इतश्चिन्तामणिर्दिव्य
इतः पिण्ड्याकखण्डकं ध्यानेन चेदुभे लभ्ये क्वाद्रियन्तां विवेकिनः। 21 श्लोकः। स्वसंवेदन् सुव्यक्तस्तनुमात्रो निरत्ययः अत्यन्तसौख्यवानात्मा लोकालोकविलोकनः। 22 श्लोकः। संयम्ये कर्णग्राम मेकाग्रत्वेन चेतसः आत्मानमात्मवान् ध्यायेदात्मनैवात्मनि स्थितम्। 23 श्लोकः। अज्ञानोपास्तिरज्ञानं ज्ञानं ज्ञाने समाश्रयः ददाति यत्तु यस्यास्ति सुप्रसिद्धमिदं वचः। 24 श्लोकः। परिशहाद्य विज्ञानादास्त्रवस्य निरोधिनी जायतेऽध्यात्मयोगेन कर्मणामाशु निर्जरा। 25 श्लोकः। कष्टस्य कर्ताहमिति सम्बन्धः स्याद्वयोर्द्वयोः ध्यानं ध्येयं यदात्मेव सम्बन्धः कीदृशस्तदा। 26 श्लोकः। बध्यते मुच्यते जीवः सममो निर्ममः क्रमात् तस्मात् सर्वप्रयत्नेन निर्ममत्वं विचिन्तयेत्। 27 श्लोकः। एकोऽहं निर्ममः शुद्धो ज्ञानी योगीन्द्रगोचरः बाह्यसंयोगजा भावा मत्तः सर्वेऽपि सर्वथा। 28 श्लोकः। दुःखः सन्दोहभागित्वं संयोगादिः देहिनां त्यजाम्येनं ततः सर्वं मनोवाक्कायकर्मभिः। 29 श्लोकः। न मे मृत्युः कुतो भीतिर्न मे व्याधिः कुतो व्यथा नाहं बालो न वृद्धोऽहं नायुवैतानि पुद्गले। 30 श्लोकः। भुक्तोज्जिता मुहुर्मोहान् मया सर्वेऽपि पुद्गला उच्छिष्टे स्विवतेष्वद्य मम विद्यस्य का स्पृहा। 31 श्लोकः। कर्म कर्म हितावन्ति जीवो जीवहितस्पृह स्वस्वप्रभाव भूयस्त्वे स्वार्थं को वा न वाञ्छति। 32 श्लोकः। परोकृतिमुत्सृज्य स्वोपकार परो भव उपकुर्वन् परस्याज्ञो दृश्यमानस्य लोकवत्। 33 श्लोकः। गुरूपदेशाद्भयासात् संवित्तैः स्वपरान्तरं जानाति यः स जानाति मोक्षसौख्यं निरन्तरम्। 34 श्लोकः। स्वस्मिन् सदभिलाषित्वाद् भीष्टज्ञापकत्वतः स्वयं हितप्रयोत्कृत्वादात्मैव गुरुरात्मनः। 35 श्लोकः। नाज्ञो विज्ञत्वमायाति विज्ञो नाज्ञत्वमृच्छति निमित्तमात्रमन्यस्तु गतेर्धर्मास्ति कायवत्। 36 श्लोकः। अभवच्चित्तविक्षेप एकान्ते तत्त्वसंस्थितः अभ्यस्यैदभियोगेन योगी तत्त्वं निजात्मनः। 37 श्लोकः। यथा यथा समायाति संवित्तौ तत्त्वमुत्तमं तथा तथा न रोचन्ते विषयाः सुलभापि। 38 श्लोकः। यथा यथा न रोचन्ते विषयाः सुलभा अपि तथा तथा समायाति संवित्तौ तत्त्वमुत्तमम्। 39 श्लोकः। निशामयति निःशेषमिन्द्रजालोपमं जगत् स्पृहयत्यात्मलाभाय गत्वा न यत्रानुतप्यते। 40 श्लोकः। इच्छत्येकान्तसंवासं निर्जनं जनितादरः निजकार्यवशात् किञ्चित् दुक्त्वा विस्मरति द्रुतम्। 41 श्लोकः। ब्रुवन्नपि हि न ब्रूते गच्छन्नपि न गच्छति स्थिरीकृतात्मतत्त्वस्तु पश्यन्नपि न पश्यति।
द्विचत्वारिंशत् श्लोकः। किमिदं कीदृशं कस्य कस्मात् क्वेत्त विशेषयन् स्वदेहमपि नावैति योगी योगपरायणः। त्रिचत्वारिंशत् श्लोकः। यो यत्र निवसन्नास्ति स तत्र कुरुते रतिं यो यत्र रमते तस्मादन्यत्र स न गच्छति। चतुश्चत्वारिंशत् श्लोकः। अगच्छन्नस्तद्विशेषाणां न विज्ञश्च जायते अज्ञातद्विशेषस्तु बध्यते न विमुच्यते। पञ्चचत्वारिंशत् श्लोकः। परापरस्ततो दुःखमात्मैवात्मा ततः सुखम् अतएव महात्मानस्तन्निमित्तं कृतोद्यमाः। षट्चत्वारिंशत् श्लोकः। अविद्वान् पुद्गलद्रव्यं योऽभिनन्दति तस्य तत् न जातु जन्तोः सामीप्यं चतुर्गतिषु मुञ्चति। सप्तचत्वारिंशत् श्लोकः। आत्मानुष्ठाननिष्ठस्य व्यवहारबहिस्थितेः जायते परमानन्दः कश्चिद्योगेन योगिनः। अष्टचत्वारिंशत् श्लोकः। आनन्दो निर्दहत्युद्धं कर्मेन्दन्मनारतं न चासौ खिद्यते योगी बहिर्दुःखेष्वचेतनः। 49 श्लोकः। अविद्याभिदुरं ज्योतिः परं ज्ञानमयं महत् तत्प्रवष्टव्यं तदेष्टव्यं तद्द्रष्टव्यं मुमुक्षुभिः। 50 श्लोकः। जीवोऽन्यः पुद्गलश्चान्य इत्यसौ तत्त्वसङ्ग्रहः यदन्यदुच्यते किञ्चित् सोऽस्तु तस्यैव विस्तरः। 51 श्लोकः। इष्टोपदेशमिति सम्यगधीत्यधीमान् मानापमानसमतां समताद्वितन्य मुक्ताग्रहो विनिवसन् सजनेवनेवा मुक्तिश्रियं निरुपममुपयाति भव्यः। इति पूज्यपादस्वामी विरचितः ष्टोपदेशस्य समाप्तिः। जय जिनेन्द्र।